पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम अनुसन्दधामि भगवदा गीते भवद्वेषिणीम् नमोऽस्तुते व्यास विशालबुद्धे मुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णा प्रज्वालितो ज्ञानमया प्रदीपः प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवम् कंसचाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरननदी वैवर्तक केशवा पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् ज्ञानाख्यानककेसरम् हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैर्हरः पीयमानं मुदा भूयात् भारत पंकजं कलिमला प्रध्वंसेन सेयसि मूकं करोति
वाचालम् मूकं करोति वाचालम् पङ्गो लङ्घयते गिरिम् अङ्गोलङ्घयते गिरिम् यत्कृपातमहं वन्दे यत्कृपातमहं वन्दे परमानन्दमाधवम् परमानन्दमाधवम् अथ गीतामाहात्म्यम् अथ गीतामाहात्म्यम् गीताशास्त्रम् इदं पुण्यम् गीताशास्त्रम् इदं पुण्यम् य पठ्येत प्रयत पुमान् विष्णो पदमवाप्नोति विष्णोपदमवाप्नोति भयशोकादिवर्जिता भयशोकादिवर्जिता गीताध्ययनशीलस्य गीताध्ययनशीलस्य प्राणायामपरस्य च प्राणायामपरस्य च नैव सन्ति हि पापानि नैव सन्ति पापानि पूर्वजन्म कृतानि च पूर्वजन्म कृतानि च मलनिर्मोचनं पुंसाम् फलनिर्मोचनं पुंसाम् जलस्नानं दिने दिने जलस्नानं दिने दिने सकृद्गीताम्भसे स्नानम् सकृद्गीतामसि स्नानम् संसारमलनाशनम् संसारमलनाशनम् गीता सुगीता कर्तव्या गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः किमन्ये शास्त्रविस्तरेण या स्वयं पद्मनाभस्य या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता मुखपद्मादिनी सुरा भारतामृत सर्वस्वम् भारतामृत सर्वस्वम् विष्णोर्वक्त्वाद्विनिसृतम् विष्णोर्वक्त्रादिनी सुतम् गीता गङ्गोदकम् पीत्वा गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते सर्वोपनिषदो गावो सर्वं मनीषयो गावो दुग्धा गोपालनन्दन दुर्गा गोपालनन्दन पार्थो वत्स सुधीर्भोक्ता पार्थो वत्सनिर्भोक्ता दुग्धं गीतामृतं महत् दुर्गं गीतामृतं महत् एकं शास्त्रं देवकी पुत्रगीतम् एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि एको मन्त्रस्य नामानि यानि कर्मापेकं तस्य देवस्य सेवा कर्मापेकं तस्य देवस्य सेवा अथ ध्यानम् अध्यानम् शान्ताकारं भुजगशयनम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् पद्मनाभं सुरेशं विश्वाधारं गगनसदृशम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यम् योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरम् वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम् सर्वलोकैकनाथं
यं ब्रह्मा वरुणेन्द्र रुद्रमरुता यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुन्वन्ति दिव्यैस्तवैर् शृण्वन्ति दिव्यस्तवैः वेदे असाङ्गपदक्रमोपनिषदैर् गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा